श्री कुब्जिका वर्णना स्तोत्रम्। नीलोत्पलदला श्यामा षड्वक्त्रा षट्प्रकाशका चिच्छक्तिरष्टादशाख्या बाहू द्वादश संयुता सिंहासना सुखासीना प्रेतपद्मोपरि स्थिता कुलकोटि सहस्राख्या कर्कोटो मेखला स्थितः तक्षकेणोपरिष्टाच्च गले हारश्च वासुकिः कुलिकः कर्णयो यस्याः कूर्मः कुण्डलमण्डलः भ्रुवोः पद्मो महापद्मो वामे नागः कपालकः अक्षसूत्रं च खट्वाङ्गम् शङ्खं पुस्तं च दक्षिणे त्रिशूलं दर्पणं खड्गं रत्नमालाङ्कुशं धनुः श्वेतमूर्धं मुखं देव्या ऊर्ध्वा श्वेतं तथा परम् पूर्वास्यं पाण्डुरं क्रोधी दक्षिणं कृष्णवर्णकम् हिमकुन्देन्दुभं सौम्यम् ब्रह्मा पादतले स्थितः विष्णुस्थो जघने रुद्रो हृदि कण्ठे तथेश्वरः सदाशिवो ललाटे स्याच्छिवस्तस्योर्ध्वतः स्थितः अघूर्णिता कुब्जिकैवं ध्येया पूजादिकर्मसु। इति श्रीकुब्जिका वर्णना स्तोत्रम्।